ऐं ह्रीं श्रीं श्रीमात्रे नमः। ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ऐं ग्लौं ऐं वाराही देव्यै नमः। महार्णवे निपतिताम् उद्धरन्तीं वसुन्धरां महादंष्ट्रां महाकायां नमाम्युन्मत्तभैरवीं मुसलासिलसद्घण्टा हलोद्यत्करपङ्कजां गदावरदसंयुक्तां वाराहीनीरदप्रभाम्। ॐ लघुवाराही देव्यै नमः। रक्ताम्भोरुहकर्णगोपरिगते शावासने संस्थितां मुण्डस्रक्परिराजमानहृदयां नीलाश्मसद्रोचिषम् हस्ताब्जैर्मुसलं हलाभयवरान् सम्बिभ्रतीं सत्कुचां वार्ताळीमरुणाम्बरां त्रिनयनां वन्दे वराहाननाम्। ॐ वार्ताळी वाराही देव्यै नमः। रक्तामश्वाधिरूढां शशिधरकलशाबद्धमौलिं त्रिनेत्रां पाशेनाबध्य साध्यां स्मरशरविवशां दक्षिणेनानयन्तीं हस्तेनान्येन वेत्रं वरकनकमयं धारयन्तीं मनोज्ञां देवीं ध्यायेदजस्रं कुचभरनमितां दिव्यहाराभिरामाम्। ॐ अश्वारूढवाराही देव्यै नमः। वाराही धूम्रवर्णा च भक्षयन्ती रिपून् सदा पशुरूपान् मुनिसुरैर्वन्दितां धूम्ररूपिणीम्। ॐ धूम्रवाराही देव्यै नमः। नमस्ते अस्त्रवाराही वैरिप्राणापहारिणी गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः शत्रुरूपपशून् हत्वा आशुमांसं च भक्षय वाराहि त्वां सदा वन्दे वन्द्ये चास्त्रस्वरूपिणी। ॐ अस्त्रवाराही देव्यै नमः। गुञ्जानिर्मितहारभूषितकुचां सद्यौवनोल्लासिनीं हस्ताभ्यां रुकपालखड्गलतिके रम्ये मुदा बिभ्रतीं रक्तालङ्कृतिवस्त्रलेपनलसद्देहप्रभां ध्यायताम् नॄणां श्रीसुमुखीं शवासनगतां स्युः सर्वदा सम्पदः। ॐ सुमुखी वाराही देव्यै नमः। विद्युद्रोचिर्हस्तपद्मैर्दधाना पाशं शक्तिं मुद्गरं चाङ्कुशं च नेत्रोद्भूतैर्वीतिहोत्रैस्त्रिनेत्रा वाराहीनः शत्रुवर्गं क्षिणोतु। ॐ निग्रहवाराही देव्यै नमः। मेघश्यामरुचिं मनोहरकुचां नेत्रत्रयोद्भासितां कोलास्यां शशिशेखरामचलया दंष्ट्रातले शोभिनीं बिभ्राणां स्वकराम्बुजैरसिलतां चर्मासि पाशं सृणिम् वाराहीमनुचिन्तयेद्धयवरारूढां शुभालङ्कृतिम्। ॐ स्वप्नवाराही देव्यै नमः।
तारे तारिणि देवि विश्वजननी प्रौढप्रतापान्विते तारे दीक्ष विपक्ष पक्षदलिनी वाचाचला वारुणी लक्ष्मीकारिणि कीर्तिधारिणि महासौभाग्यसन्धायिनी रूपं देहि यशश्च सततं वश्यं जगत्यावृतम् ॐ वश्यवाराही देव्यै नमः। घोणीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्चन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विता ॐ किरातवाराही देव्यै नमः। रक्ताम्बुजे प्रेतवरासनस्थामर्थोरुकामार्भटिकासनस्थाम् दंष्ट्रोल्लसत्पोत्रिमुखारविन्दां कोटीरसञ्चिन्नहिमांशुरेखाम् हलं कपालं दधतीं कराभ्यां वामेतराभ्यां मुसलेष्टदौ च रक्ताम्बरां रक्तपटोत्तरीयां प्रवालकर्णाभरणां त्रिनेत्रां श्यामां समस्ताभरणं सृगाढ्यां वाराहि संज्ञां प्रणमामि नित्यम् ॐ बृहद्वाराही देव्यै नमः। प्रत्यग्रारुणसङ्काश पद्मान्तर्गर्भसंस्थिताम् इन्द्रनीलमहातेजः प्रकाशां विश्वमातरम् कदम्बमुण्डमालाढ्यां नवरत्नविभूषिताम् अनर्घ्यरत्नघटित मुकुटश्रीविराजिताम् कौशेयार्धोरुकां चारु प्रवालमणिभूषणाम् दण्डेन मुसलानापि वरदेनाभयेन च विराजितचतुर्बाहुं कपिलाक्षीं सुमध्यमाम् नितम्बिनीमुत्पलाभां कठोरघनसत्कुचाम् ॐ महावाराही देव्यै नमः। మా వీడియోలను చూస్తూ మమ్మల్ని ఆదరిస్తున్న ప్రేక్షకులందరికీ మా ధన్యవాదములు. మరిన్ని దేవతా స్తోత్రములు, పండుగల విశిష్టతలు, ఆధ్యాత్మిక విశేషముల కోసం తప్పకుండా మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేయండి. ఇంకా ఏమైనా స్తోత్రములు మా ఛానల్ ద్వారా వినాలి అనుకుంటే కామెంట్ రూపంలో తెలియచేయండి.